न विद्यते यस्य च जन्म कर्म वा। न नामरूपे गुणदोष एव वा। तथापि लोकाप्ययसम्भवाय या स्वमायया तान्यनुकालमृच्छति। तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे। नम आत्मप्रदीपाय साक्षिणे परमात्मने। नमो गिरां विदूराय मनसश्चेतसामपि। सत्त्वेन प्रतिलभ्याय नैष्कर्म्येन विपश्चिता। नमः कैवल्यनाथाय निर्वाणसुखसंविदे। नमः शान्ताय घोराय मूढाय गुणधर्मिणे। निर्विशेषाय साम्याय।